ह्रीं शिखाया मे हंस पातु शौ मे पातु ब्रह्मरन्ध्रके सर्वदा रौं च मां पातु वामदक्षे भागयोः ऐं ह्रीं श्रीं सर्वदा पातु षोडशी सुन्दरी परा ह्रीं ह्रीं क्लीं सर्वदा पातु ऐं सौं ॐ पातु मे सदा ह्रीं श्रीं ऐं पातु सर्वत्र क्रौं रं लं ह्रीं सदा मम क्लीं हंसकललेहली मे पातु सदा सौ क्लीं ममात्मा सौं ऐं ह्रीं क्लीं श्रिया पातु सबीजा षोडशाक्षरी अपादमस्तकं पातु महात्रिपुरसुन्दरी श्रीजयन्ती मस्तके मां पातु नित्यं विभूतये ह्रीं मङ्गला सदा नेत्रे पातु सर्वार्थसिद्धये क्लीं कालिका कर्णयुग्मं पातु सर्वशुभावहा ऐं भारती घ्राणयुग्मं पातु सर्वजयाप्तये सौः करालीमुखं पातु सर्वलोकवशाप्तये ऐं शारदा सदा वाचं पातु साहित्यसिद्धये ॐ कपालिनी मे कर्णो पातु सद्गानसिद्धये ह्रीं दुर्गा सहिता पातु स्कन्धो देशौ सदा मम श्रीं क्षमसहिता पातु हृदयं मम सर्वदा ककारसहिता धात्री पार्श्वयुग्मं सदावतु एकारसहिता स्वाहा पातु मे जठरं सदा इकारसहिता नाभिं स्वधा मां सर्वदावतु लकारसहिता ब्राह्मी पृष्ठदेशं सदावतु ह्रङ्कारस्सह माहेशी कटिं पातु सदा मम हकारसहिता गुह्यं कौमारी पातु सर्वदा सकारसहिता पातु वैष्णवी गुददेशकं हकारसहिता गुह्यं कौमारी पातु सर्वदा सकारसहिता पातु वैष्णवी गुददेशकं ककारयुक्तवाराही झयुग्मं तसदावतु हकारसहिता जानु युग्मं माहेन्द्रिमेवतु लकारयुक्ता चामुण्डा जङ्घायुग्मं सदावतु ह्रीङ्कारसहिता गुल्फं युग्मं लक्ष्मी सदावतु सकारयुक्ता मे पायात् युग्मे वा शिवदूतिका ककारसहिता प्राच्यां चण्डा रक्षतु सर्वदा लकारसहिताग्नेयां प्रचण्डा सर्वदावतु ह्रीङ्कारसहिता पातु दक्षिणे चण्डनायिका सौकारसहिता चण्ड वेगेनी निवृतेवतु ऐङ्कारसंयुता चण्ड प्रकाशा पातु पश्चिमे क्लीङ्कारसहिता पातु चण्डिका वायुगोचरे ह्रीङ्कारसहिता पातु चामुण्डा चोत्तरे मम श्रीङ्कारसहिता रौद्री पायाद्देशान्यके मम ऊर्ध्वं ब्रह्माणि मे रक्षेत् षोडशी सह सर्वदा अधस्ताद्वैष्णवी रक्षेत् पुनः षोडशी संयुता सर्वाङ्गं सर्वदा पातु संहिता भुवनेश्वरी जले दालानलेरण्ये मोहोत्पाते च सागरे दिवारात्रौ च मे रक्षेत् देवीं तारत्रयी मम इदं तु तुरिता संहितं षोडशाक्षरिकात्तमम् अवेद्यं कवचं वेद्यं मन्त्रबीजसमन्वितं योगिनी चक्रसहितं तव प्रीत्या प्रकाशितं धारयस्व मया दत्तं गोपिनीयं सुपुत्रगं न पुत्राय न शिष्याय बन्धुभ्यो च प्रकाशयेद इदं त्रिपुरसुन्दर्यात् स्तुतीयं कवचं शुभं गोपनीयं प्रयत्नेन मन्त्रवर्कक्रमोदितं प्रतारारभ्य सायन्तं कर्मवेदात्मौक्तिकं
तत्फलं सबवाप्नोति तुरीयकवचव्रतं दशदा मातृकान्यासं लघुषोडाः ततः परं शक्तिन्यासं महाषोडां कृत्वा बाह्यान्तरं न्यसेत श्रीविद्यायां महान्यासं क्रमात् सावर्णतां व्रजेत पूजान्ते यत्फलं प्राप्त्यं तत्फलं कवचे व्रते संवत्सां दुग्धसंहिता साधकः कामधेनुवत त्रैलोक्यविजयादेयं कवचं परमाद्भुतं यथा चिन्तामनो पुत्र मनसा परिकल्पते तत्सर्वं लभते शीघ्रं मम वाक्यान्न संशयः सायुरारोग्य ऐश्वर्यं सदा सम्पत्प्रवर्धनं कवचस्य प्रभावेन त्रैलोक्यविजयी भवेत् अधिदीक्षात् नादेयं श्रद्धा विनिहतात्मने नाख्येयं यस्य कस्यापि कृतघ्नाय ततायिने शान्ताय गुरुभक्ताय देयं शुद्धाय साधने अज्ञातवा कवचं चेदं यो जपेत् परमदेवतां सिद्धिर्न जायते वत्स कल्पकोटिशतैरपि स एद च साक्षात् गुरु कवचं यस्तु पुस्तक त्रिरत्नं पठये नित्यं कवचं परममुत्तमं निशार्धे जपकाले वा शतप्रतं मन्त्रमन्त्रकः जगद्वन्द्यं भवेच्छिन्नं नात्र कार्या विचारणा सप्तकोटिमहामन्त्रा सवर्णा सुगणान्विताः सर्वे प्रसन्नतां यान्ति सत्यं सत्यं न संशयः इति ते कथितं दिव्यं सगुणे भजनक्रमं निर्गुणं परमं वक्षे तुरीयं कवचं शृणु कवचस्य महात्मानं वर्णितं नैव शक्तये मूलादिब्रह्मरन्ध्रान्तं श्रीचक्रं समुदीरतेत देहमध्ये च सर्वस्वं श्रीचक्रं चिन्तयेत्सुता पञ्चाविंशत्पदं च अतुलं वितलं तथा सुतलं तातलातलं महातलं च पञ्चकं रसातलं षष्ठं वक्षे सप्तमं पातलोककं भूर्भुवस्वरमकेमेता मन्लोका जनस्तथा तपश्च सप्तलोकश्च भुवनानि चतुर्दश सर्वं श्रीभुवनं चैव निकारं विञ्चितयेत मानसे पूजयेध्यात्वा ज्योतिरूपं शुचिन्मम कवचं प्रदये वत्स राजराजेश्वरो भवेत् इति परमं रहस्यं सर्वमन्त्रार्थसारं भजते परमं भक्त्या निष्ठरं निर्मलत्वमम् इति श्रीपरमरहस्यं सर्वमन्त्रार्थसारं भजते परमभक्त्या निष्ठलं निर्मलत्वमम् विलसित भुवि मध्ये पुत्रपौत्राभिवृद्धिं धनसकलसमृद्धिं भोगमोक्षफलप्रदम् ॐ भोगमोक्षफलप्रदम् ॐ नम इति ॐ ह्रीं शिखाया मे हंस पातु शौ मे पातु ब्रह्मरन्ध्रके सर्वदा रौं च मां पातु वामदक्षे भागयोः ऐं ह्रीं श्रीं सर्वदा पातु षोडशी सुन्दरी परा ह्रीं ह्रीं क्लीं सर्वदा पातु ऐं सौं ॐ पातु मे सदा ह्रीं श्रीं ऐं पातु सर्वत्र क्रौं रं लं ह्रीं सदा मम क्लीं हं सकलले ह्रीं मे पातु सदा सौ क्लीं ममात्मा सौं ऐं ह्रीं क्लीं श्रिया पातु सबीजा षोडशाक्षरी अपादमस्तकं पातु महात्रिपुरसुन्दरी श्रीजयन्ती मस्तके मां पातु नित्यं विभूतये ह्रीं मङ्गला सदा नेत्रे पातु सर्वार्थसिद्धये क्लीं कालिका कर्णयुग्मं पातु सर्वशुभावहा ऐं भारती घ्राणयुग्मं
पातु सर्वजयाप्तये सौः करालीमुखं पातु सर्वलोकवशाप्तये ऐं शारदा सदा वाचं पातु साहित्यसिद्धये ॐ कपालिनी मे कर्णो पातु सद्गानसिद्धये ह्रीं दुर्गा सहिता पातु स्कन्धो दैशौ सदा मम श्रीं क्षमसहिता पातु हृदयं मम सर्वदा ककारसहिता धात्री पार्श्वयुग्मं सदावतु एकारसहिता स्वाहा पातु मे जठरं सदा इकारसहिता नाभिं स्वधा मां सर्वदावतु लकारसहिता ब्राह्मी पृष्ठदेशं सदावतु ह्रङ्कारस्सह माहेशी कटिं पातु सदा मम हकारसहिता गुह्यं कौमारी पातु सर्वदा सकारसहिता पातु वैष्णवी गुददेशकम् हकारसहिता गुह्यं कौमारी पातु सर्वदा सकारसहिता पातु वैष्णवी गुददेशकम् ककारयुक्तवाराही झयुग्मं तसदावतु हकारसहिता जानु युग्मं माहेन्द्रिमेवतु लकारयुक्ता चामुण्डा जङ्घायुग्मं सदावतु ह्रीङ्कारसहिता गुल्फं युग्मं लक्ष्मी सदावतु सकारयुक्ता मे पायात् युग्मे वा शिवदूतिका ककारसहिता प्राच्यां चण्डा रक्षतु सर्वदा लकारसहिता ज्ञेयां प्रचण्डा सर्वदावतु ह्रीङ्कारसहिता पातु दक्षिणे चण्डनायिका सौकारसहिता चण्ड वेगेनी निवृतेवतु ऐङ्कारसंयुता चण्ड प्रकाशा पातु पश्चिमे क्लिङ्कारसहिता पातु चण्डिका वायुगोचरे ह्रीङ्कारसहिता पातु चामुण्डा चोत्तरे मम श्रीङ्कारसहिता रौद्री पायाद्देशान्यके मम ऊर्ध्वं ब्रह्माणि मे रक्षेत् षोडशी सह सर्वदा अधस्ताद्वैष्णवी रक्षेत् पुनः षोडशी संयुता सर्वाङ्गं सर्वदा पातु संहिता भुवनेश्वरे जले दालानलेरण्ये मोहोत्पाते च सागरे दिवारात्रौ च मे रक्षेत् देवीं तारत्रयी मम इदं तु तुरिता संहितं षोडशाक्षरिकात्तमम् अवेद्यं कवचं वेद्यं मन्त्रबीजसमन्वितं योगिनी चक्रसहितं तव प्रीत्या प्रकाशितं धारयस्व मया दत्तं गोपिनीयं सुपुत्रगं न पुत्राय न शिष्याय बन्धुभ्यो च प्रकाशयेद इदं त्रिपुरसुन्दर्यात् स्तुतीयं कवचं शुभं गोपनीयं प्रयत्नेन मन्त्रवर्कक्रमोदितं प्रतारारभ्य सायन्तं कर्मवेदात्मोक्तिकं तत्फलं सववाप्नोति तुरीयकवचव्रतं दशदा मातृकान्यासं लघुषोडा ततः परं शक्तिन्यासं महाषोडां कृत्वा बाह्यान्तरं न्यसेत श्रीविद्यायां महान्यासं क्रमात् सावर्णतां व्रजेत पूजान्ते यत्फलं प्राप्त्यं तत्फलं कवचे व्रते संवत्सां दुग्धः संहिता साधकः कामधेनुवत त्रैलोक्यविजयादेयं कवचं परमाद्भुतं यथा चिन्तामनो पुत्र मनसा परिकल्पते तत्सर्वं लभते शीघ्रं मम वाक्यान्न संशयः सायुरारोग्य ऐश्वर्यं सदा सम्पत्प्रवर्धनं कवचस्य प्रभावेन त्रैलोक्यविजयी भवेत् अधिदीक्षात् नादेयं श्रद्धा विनिहतात्मने नाख्येयं यस्य कस्यापि कृतघ्नाया ततायिने शान्ताय गुरुभक्ताय देयं शुद्धाय साधने अज्ञातवा कवचं चेदं यो जपेत् परमदेवतां सिद्धिर्न जायते वत्स कल्पकोटिशतैरपि
स एदच साक्षात् गुरु कवचं यस्तु पुस्तक त्रिरत्नं पठते नित्यं कवचं परममुत्तमं निशार्धे जपकाले वा शतप्रतं मन्त्रमन्त्रकः जगद्वन्द्यं भवेच्छिन्नं नात्र कार्या विचारणा सप्तकोटिमहामन्त्रा सवर्णा सुगणान्विताः सर्वे प्रसन्नतां यान्ति सत्यं सत्यं न संशयः इति ते कथितं दिव्यं सगुणे भजनक्रमं निर्गुणं परमं वक्षे तुरीयं कवचं शृणु कवचस्य महात्मानं वर्णितं नैव शक्तये मूलादिब्रह्मरन्ध्रान्तं श्रीचक्रं समुदीरतेत देहमध्ये च सर्वस्वं श्रीचक्रं चिन्तयेत्सुता पञ्चाविंशत्पदं च अतुलं वितलं तथा सुतलं तातलातलं महातलं च पञ्चकं रसातलं षष्ठं वक्षे सप्तमं पातलोककं भूर्भुवस्वरमकेमेता मन्लोका जनस्तथा तपश्च सप्तलोकश्च भुवनानि चतुर्दश सर्वं श्रीभुवनं चैव निकारं विञ्चितयेत मानसे पूजयेध्यात्वा ज्योतिरूपं शुचिन्मम कवचं प्रदये वत्स राजराजेश्वरो भवेत् इति परमं रहस्यं सर्वमन्त्रार्थसारं भजते परमं भक्त्या निष्ठरं निर्मलत्वमम् इति श्रीपरमरहस्यं सर्वमन्त्रार्थसारं भजते परमभक्त्या निष्ठलं निर्मलत्वमम् विलसित भुवि मध्ये पुत्रपौत्राभिवृद्धिं धनसकलसमृद्धिं भोगमोक्षफलप्रदम् ॐ भोगमोक्षफलप्रदम् ॐ नमः इति ॐ ह्रीं शिखाया मे हंस पातु शौ मे पातु ब्रह्मरन्ध्रके सर्वदा रौं च मां पातु वामदक्षे भागयोः ऐं ह्रीं श्रीं सर्वदा पातु षोडशी सुन्दरी परा ह्रीं ह्रीं क्लीं सर्वदा पातु ऐं सौं ॐ पातु मे सदा ह्रीं श्रीं ऐं पातु सर्वत्र क्रौं रं लं ह्रीं सदा मम क्लीं हं सकललेहली मे पातु सदा सौ क्लीं ममात्मा सौं ऐं ह्रीं क्लीं श्रिया पातु सबीजा षोडशाक्षरी अपादमस्तकं पातु महात्रिपुरसुन्दरी श्रीजयन्ती मस्तके मां पातु नित्यं विभूतये ह्रीं मङ्गला सदा नेत्रे पातु सर्वार्थसिद्धये क्लीं कालिका कर्णयुग्मं पातु सर्वशुभावः ऐं भारती घ्राणयुग्मं पातु सर्वजयाप्तये सौः करालीमुखं पातु सर्वलोकवशाप्तये ऐं शारदा सदा वाचं पातु साहित्यसिद्धये ॐ कपालिनी मे कर्णो पातु सद्गानसिद्धये ह्रीं दुर्गा सहिता पातु स्कन्धो दैशौ सदा मम श्रीं क्षमसहिता पातु हृदयं मम सर्वदा ककारसहिता धात्री पार्श्वयुग्मं सदावतु एकारसहिता स्वाहा पातु मे जठरं सदा इकारसहिता नाभिं स्वधा मां सर्वदावतु लकारसहिता ब्राह्मी पृष्ठदेशं सदावतु ह्रङ्कारस्सह माहेशी कटिं पातु सदा मम हकारसहिता गुह्यं कौमारी पातु सर्वदा सकारसहिता पातु वैष्णवी गुददेशकं हकारसहिता गुह्यं कौमारी पातु सर्वदा सकारसहिता पातु वैष्णवी गुददेशकं ककारयुक्तवाराही
झयुग्मं तत्सदावतु हकारसहिता जानु युग्मं माहेन्द्रमेवतु लकारयुक्ता चामुण्डा जङ्घायुग्मं सदावतु ह्रीङ्कारसहिता गुल्फं युग्मं लक्ष्मी सदावतु सकारयुक्ता मे पायात् युग्मे वा शिवदूतिका ककारसहिता प्राच्यां चण्डा रक्षतु सर्वदा लकारसहिताग्नेयां प्रचण्डा सर्वदावतु ह्रीङ्कारसहिता पातु दक्षिणे चण्डनायिका सौकारसहिता चण्ड वेगेनी निवृतेवतु ऐङ्कारसंयुता चण्ड प्रकाशा पातु पश्चिमे क्लीङ्कारसहिता पातु चण्डिका वायुगोचरे ह्रीङ्कारसहिता पातु चामुण्डा चोत्तरे मम श्रीङ्कारसहिता रौद्री पायाद्देशान्यके मम ऊर्ध्वं ब्रह्माणि मे रक्षेत् षोडशी सह सर्वदा अधस्ताद्वैष्णवी रक्षेत् पुनः षोडश संयुता सर्वाङ्गं सर्वदा पातु संहिता भुवनेश्वरे जले दालानलेरण्ये मोहोत्पाते च सागरे दिवारात्रौ च मे रक्षेत् देवीं तारत्रयी मम इदं तु तुरिता संहितं षोडशाक्षरिकात्तमम् अवेद्यं कवचं वेद्यं मन्त्रबीजसमन्वितं योगिनी चक्रसहितं तव प्रीत्या प्रकाशितं धारयस्व मया दत्तं गोपिनीयं सुपुत्रगं न पुत्राय न शिष्याय बन्धुभ्यो च प्रकाशयेद इदं त्रिपुरसुन्दर्यात् स्तुतीयं कवचं शुभं गोपनीयं प्रयत्नेन मन्त्रवर्कक्रमोदितं प्रतारारभ्य सायन्तं कर्मवेदात्मौक्तिकं तत्फलं सववाप्नोति तुरीयकवचव्रतं दशदा मातृकान्यासं लघुषोडा ततः परं शक्तिन्यासं महाषोडां कृत्वा बाह्यान्तरं न्यसेत श्रीविद्यायां महान्यासं क्रमात् सावर्णतां व्रजेत पूजान्ते यत्फलं प्राप्त्यं तत्फलं कवचे व्रते संवत्सां दुग्धसंहिता साधकः कामधेनुवत त्रैलोक्यविजयादेयं कवचं परमाद्भुतं यथा चिन्तामणो पुत्र मनसा परिकल्पते तत्सर्वं लभते शीघ्रं मम वाक्यान्न संशयः सायुरारोग्य ऐश्वर्यं सदा सम्पत्प्रवर्धनं कवचस्य प्रभावेन त्रैलोक्यविजयी भवेत् अधिदीक्षात् नादेयं श्रद्धा विनिहतात्मने नाख्येयं यस्य कस्यापि कृतघ्नाय ततायिने शान्ताय गुरुभक्ताय देयं शुद्धाय साधने अज्ञातवा कवचं चेदं यो जपेत् परमदेवतां सिद्धिर्न जायते वत्स कल्पकोटिशतैरपि स एद च साक्षात् गुरु कवचं यस्तु पुस्तक त्रिरत्नं पठये नित्यं कवचं परममुत्तमं निशार्धे जपकाले वा शतप्रतं मन्त्रमन्त्रकः जगद्वन्द्यं भवेच्छिन्नं नात्र कार्या विचारणा सप्तकोटिमहामन्त्रा सवर्णा सुगणन्विताः सर्वे प्रसन्नतां यान्ति सत्यं सत्यं न संशयः इति ते कथितं दिव्यं सगुणे भजनक्रमं निर्गुणं परमं वक्षे तुरीयं कवचं शृणु कवचस्य महात्मानं वर्णितं नैव शक्तये मूलादिब्रह्मरन्ध्रान्तं श्रीचक्रं समुदीरतेत देहमध्ये च सर्वस्वं श्रीचक्रं चिन्तयेत्सुता पञ्चाविंशत्पदं च अतुलं वितलं तथा सुतलं तातलातलं महातलं च पञ्चकं रसातलं षष्ठं वक्षे सप्तमं पातलोककं भूर्भुवस्वरमकेमेता मन्लोका जनस्तथा तपश्च सप्तलोकश्च भुवनानि चतुर्दश
सर्वं श्रीभुवनं चैव निकारं विञ्चतयेत मानसे पूजयेध्यात्वा ज्योतिरूपं शुचिन्मम कवचं प्रदये वत्स राजराजेश्वरो भवेत् इति परमं रहस्यं सर्वमन्त्रार्थसारं भजते परमं भक्त्या निश्चरं निर्मलत्वमम् इति श्रीपरमरहस्यं सर्वमन्त्रार्थसारं भजते परमभक्त्या निश्चलं निर्मलत्वमम् विलसित भुवि मध्ये पुत्रपौत्राभिवृद्धिं धनसकलसमृद्धिं भोगमोक्षफलप्रदम् ॐ भोगमोक्षफलप्रदम् ॐ नम इति ॐ ह्रीं शिखाया मे हंसः पातु सौमे पातु ब्रह्मरन्ध्रके सर्वदा रौं च मां पातु वामदक्षे भागयोः ऐं ह्रीं श्रीं सर्वदा पातु षोडशी सुन्दरी परा ह्रीं ह्रीं क्लीं सर्वदा पातु ऐं सौं ॐ पातु मे सदा ह्रीं श्रीं ऐं पातु सर्वत्र क्रौं रं लं ह्रीं सदा मम क्लीं हं सकललेहली मे पातु सदा सौ क्लीं ममात्मा सौं ऐं ह्रीं क्लीं श्रिया पातु सबीजा षोडशाक्षरी अपादमस्तकं पातु महात्रिपुरसुन्दरी श्रीजयन्ती मस्तके मां पातु नित्यं विभूतये ह्रीं मङ्गला सदा नेत्रे पातु सर्वार्थसिद्धये क्लीं कालिका कर्णयुग्मं पातु सर्वशुभावहा ऐं भारती घ्राणयुग्मं पातु सर्वजयाप्तये सौः करालीमुखं पातु सर्वलोकवशाप्तये ऐं शारदा सदा वाचं पातु साहित्यसिद्धये ॐ कपालिनी मे कर्णो पातु सद्गानसिद्धये ह्रीं दुर्गा सहिता पातु स्कन्धो देशौ सदा मम श्रीं क्षमसहिता पातु हृदयं मम सर्वदा ककारसहिता धात्री पार्श्वयुग्मं सदावतु एकारसहिता स्वाहा पातु मे जठरं सदा इकारसहिता नाभिं स्वधा मां सर्वदावतु लकारसहिता ब्राह्मी पृष्ठदेशं सदावतु ह्रङ्कारस्सह माहेशी कटिं पातु सदा मम हकारसहिता गुह्यं कौमारी पातु सर्वदा सकारसहिता पातु वैष्णवी गुददेशकं हकारसहिता गुह्यं कौमारी पातु सर्वदा सकारसहिता पातु वैष्णवी गुददेशकं ककारयुक्तवाराही झयुग्मं तसदावतु हकारसहिता जानु युग्मं माहेन्द्रिमेवतु लकारयुक्ता चामुण्डा जङ्घायुग्मं सदावतु ह्रीङ्कारसहिता गुल्फं युग्मं लक्ष्मी सदावतु सकारयुक्ता मे पायात् युग्मे वा शिवदूतिका ककारसहिता प्राच्यां चण्डा रक्षतु सर्वदा लकारसहिताग्नेयां प्रचण्डा सर्वदावतु ह्रीङ्कारसहिता पातु दक्षिणे चण्डनायिका सौकारसहिता चण्ड वेगेनी निवृतेवतु ऐङ्कारसंयुता चण्ड प्रकाशा पातु पश्चिमे क्लीङ्कारसहिता पातु चण्डिका वायुगोचरे ह्रीङ्कारसहिता पातु चामुण्डा चोत्तरे मम श्रीङ्कारसहिता रौद्री पायाद्देशान्यके मम ऊर्ध्वं ब्रह्माणि मे रक्षेत् षोडशी सह सर्वदा अधस्ताद्वैष्णवी रक्षेत्
पुनः षोडशी संयुता सर्वांगं सर्वदा पातु संहिता भुवनेश्वरे जले दालानलेरण्ये मोहोत्पाते च सागरे दिवारात्रौ च मे रक्षेत् देवीं तारत्रयी मम इदं तु तुरिता संहितं षोडशाक्षरिकात्तमम् अवेद्यं कवचं वेद्यं मन्त्रबीजसमन्वितं योगिनी चक्रसहितं तव प्रीत्या प्रकाशितं धारयस्व मया दत्तं गोपिनीयं सुपुत्रगं न पुत्राय न शिष्याय बन्धुभ्यो च प्रकाशयेत् इदं त्रिपुरसुन्दर्यात् स्तुतीयं कवचं शुभं गोपनीयं प्रयत्नेन मन्त्रवर्कक्रमोदितं प्रतारारभ्य सायन्तं कर्मवेदात्मोक्तिकं तत्फलं सबवाप्नोति तुरीयकवचव्रतं दशदा मातृकान्यासं लघुषोडा ततः परं शक्तिन्यासं महाषोडां कृत्वा बाह्यान्तरं न्यसेत श्रीविद्यायां महान्यासं क्रमात् सावर्णतां व्रजेत पूजान्ते यत्फलं प्राप्त्यं तत्फलं कवचे व्रते संवत्सां दुग्धसंहिता साधकः कामधेनुवत त्रैलोक्यविजयादेयं कवचं परमाद्भुतं यथा चिन्तामनो पुत्र मनसा परिकल्पते तत्सर्वं लभते शीघ्रं मम वाक्यान्न संशयः सायुरारोग्य ऐश्वर्यं सदा सम्पत्प्रवर्धनं कवचस्य प्रभावेन त्रैलोक्यविजयी भवेत् अधिदीक्षात् नादेयं श्रद्धा विनिहतात्मने नाख्येयं यस्य कस्यापि कृतघ्नाय ततायिने शान्ताय गुरुभक्ताय देयं शुद्धाय साधने अज्ञातवा कवचं चेदं यो जपेत् परमदेवतां सिद्धिर्न जायते वत्स कल्पकोटिशतैरपि स एद च साक्षात् गुरु कवचं यस्तु पुस्तक त्रिरत्नं पठये नित्यं कवचं परममुत्तमं निशार्धे जपकाले वा शतप्रतं मन्त्रमन्त्रकः जगद्वन्द्यं भवेच्छिन्नं नात्र कार्या विचारणा सप्तकोटिमहामन्त्रा सवर्णा सुगणान्विताः सर्वे प्रसन्नतां यान्ति सत्यं सत्यं न संशयः इति ते कथितं दिव्यं सगुणे भजनक्रमं निर्गुणं परमं वक्षे तुरीयं कवचं शृणु कवचस्य महात्मानं वर्णितं नैव शक्तये मूलादिब्रह्मरन्ध्रान्तं श्रीचक्रं समुदीरतेत देहमध्ये च सर्वस्वं श्रीचक्रं चिन्तयेत्सुता पञ्चाविंशत्पदं च अतुलं वितलं तथा सुतलं तातलातलं महातलं च पञ्चकं रसातलं षष्ठं वक्षे सप्तमं पातलोककं भूर्भुवस्वरमकेमेता मन्लोका जनस्तथा तपश्च सप्तलोकश्च भुवनानि चतुर्दश सर्वं श्रीभुवनं चैव निकारं विञ्चितयेत मानसे पूजयेध्यात्वा ज्योतिरूपं शुचिन्मम कवचं प्रदये वत्स राजराजेश्वरो भवेत् इति परमं रहस्यं सर्वमन्त्रार्थसारं भजते परमं भक्त्या निष्ठरं निर्मलत्वमम् इति श्रीपरमरहस्यं सर्वमन्त्रार्थसारं भजते परमभक्त्या निष्ठलं निर्मलत्वमम् विलसित भुवि मध्ये पुत्रपौत्राभिवृद्धिं धनसकलसमृद्धिं भोगमोक्षफलप्रदम् ॐ भोगमोक्षफलप्रदम् ॐ नमः इति ॐ ह्रीं शिखाया मे हंस पातु शौ मे पातु ब्रह्मरन्ध्रके सर्वदा रौं च मां पातु वामदक्षे भागयोः ऐं ह्रीं श्रीं सर्वदा पातु षोडशी सुन्दरी परा
ह्रीं ह्रीं क्लीं सर्वदा पातु ऐं सौं ॐ पातु मे सदा ह्रीं श्रीं ऐं पातु सर्वत्र क्रौं रं लं ह्रीं सदा मम क्लीं हं सकललेहली मे पातु सदा सौ क्लीं ममात्मा सौं ऐं ह्रीं क्लीं श्रिया पातु सबीजा षोडशाक्षरी अपादमस्तकं पातु महात्रिपुरसुन्दरी श्रीजयन्ती मस्तके मां पातु नित्यं विभूतये ह्रीं मङ्गला सदा नेत्रे पातु सर्वार्थसिद्धये क्लीं कालिका कर्णयुग्मं पातु सर्वशुभावहा ऐं भारती घ्राणयुग्मं पातु सर्वजयाप्तये सौः करालीमुखं पातु सर्वलोकवशाप्तये ऐं शारदा सदा वाचं पातु साहित्यसिद्धये ॐ कपालिनी मे कर्णो पातु सद्गानसिद्धये ह्रीं दुर्गा सहिता पातु स्कन्धो दैशौ सदा मम श्रीं क्षमसहिता पातु हृदयं मम सर्वदा ककारसहिता धात्री पार्श्वयुग्मं सदावतु एकारसहिता स्वाहा पातु मे जठरं सदा इकारसहिता नाभिं स्वधा मां सर्वदावतु लकारसहिता ब्राह्मी पृष्ठदेशं सदावतु ह्रङ्कारस्सह माहेशी कटिं पातु सदा मम हकारसहिता गुह्यं कौमारी पातु सर्वदा सकारसहिता पातु वैष्णवी गुददेशकं हकारसहिता गुह्यं कौमारी पातु सर्वदा सकारसहिता पातु वैष्णवी गुददेशकं ककारयुक्तवाराही झयुग्मं तसदावतु हकारसहिता जानु युग्मं माहेन्द्रिमेवतु लकारयुक्ता चामुण्डा जङ्घायुग्मं सदावतु ह्रीङ्कारसहिता गुल्फं युग्मं लक्ष्मी सदावतु सकारयुक्ता मे पायात् युग्मे वा शिवदूतिका ककारसहिता प्राच्यां चण्डा रक्षतु सर्वदा लकारसहिताग्नेयां प्रचण्डा सर्वदावतु ह्रीङ्कारसहिता पातु दक्षिणे चण्डनायिका सौकारसहिता चण्ड वेगेनी निवृतेवतु ऐङ्कारसंयुता चण्ड प्रकाशा पातु पश्चिमे क्लीङ्कारसहिता पातु चण्डिका वायुगोचरे ह्रीङ्कारसहिता पातु चामुण्डा चोत्तरे मम श्रीङ्कारसहिता रौद्री पायादेशान्यके मम ऊर्ध्वं ब्रह्माणि मे रक्षेत् षोडशी सह सर्वदा अधस्ताद्वैष्णवी रक्षेत् पुनः षोडशी संयुता सर्वाङ्गं सर्वदा पातु संहिता भुवनेश्वरी जले दालानलेरण्ये मोहोत्पाते च सागरे दिवारात्रौ च मे रक्षेत् देवीं तारत्रयी मम इदं तु तुरिता संहितं षोडशाक्षरिकात्तमम् अवेद्यं कवचं वेद्यं मन्त्रबीजसमन्वितं योगिनी चक्रसहितं तव प्रीत्या प्रकाशितं धारयस्व मया दत्तं गोपिनीयं सुपुत्रगं न पुत्राय न शिष्याय बन्धुभ्यो च प्रकाशयेद इदं त्रिपुरसुन्दर्यात् स्तुतीयं कवचं शुभं गोपनीयं प्रयत्नेन मन्त्रवर्कक्रमोदितं प्रतारारभ्य सायन्तं कर्मवेदात्मोक्तिकं तत्फलं सववाप्नोति तुरीयकवचव्रतं दशदा मातृकान्यासं लघुषोडा ततः परम् शक्तिन्यासं महाषोडां कृत्वा बाह्यान्तरं न्यसेत श्रीविद्यायां महान्यासं क्रमात् सावर्णतां व्रजेत पूजान्ते यत्फलं प्राप्त्यं
तत्फलं कवचे व्रते संवत्सां दुग्धः संहिता साधकः कामधेनुवत त्रैलोक्यविजयादेयं कवचं परमाद्भुतं यथा चिन्तामणो पुत्र मनसा परिकल्पते तत्सर्वं लभते शीघ्रं मम वाक्यान्न संशयः सायुरारोग्य ऐश्वर्यं सदा सम्पत्प्रवर्धनं कवचस्य प्रभावेन त्रैलोक्यविजयी भवेत् अधिदीक्षात् नादेयं श्रद्धा विनिहतात्मने नाख्येयं यस्य कस्यापि कृतघ्नाय ततायिने शान्ताय गुरुभक्ताय देयं शुद्धाय साधने अज्ञातवा कवचं चेदं यो जपेत् परमदेवतां सिद्धिर्न जायते वत्स कल्पकोटिशतैरपि स एद च साक्षात् गुरु कवचं यस्तु पुस्तक त्रिरत्नं पठते नित्यं कवचं परममुत्तमं निशार्धे जपकाले वा शतप्रतं मन्त्रमन्त्रकः जगद्वन्द्यं भवेच्छिन्नं नात्र कार्या विचारणा सप्तकोटिमहामन्त्रा सवर्णा सुगणान्विताः सर्वे प्रसन्नतां यान्ति सत्यं सत्यं न संशयः इति ते कथितं दिव्यं सगुणे भजनक्रमं निर्गुणं परमं वक्षे तुरीयं कवचं शृणु कवचस्य महात्मानं वर्णितं नैव शक्तये मूलादिब्रह्मरन्ध्रान्तं श्रीचक्रं समुदीरतेत देहमध्ये च सर्वस्वं श्रीचक्रं चिन्तयेत् सुता पञ्चाविंशत्पदं च अतुलं वितलं तथा सुतलं दातलातलं महातलं च पञ्चकं रसातलं षष्ठं वक्षे सप्तमं पातलोककं भूर्भुवस्वरमकेमेता मन्लोका जनस्तथा तपश्च सप्तलोकश्च भुवनानि चतुर्दश सर्वं श्रीभुवनं चैव निकारं विञ्चितयेत मानसे पूजयेध्यात्वा ज्योतिरूपं शुचिन्मम कवचं प्रदये वत्स राजराजेश्वरो भवेत् इति परमं रहस्यं सर्वमन्त्रार्थसारं भजते परमं भक्त्या निष्ठरं निर्मलत्वमम् इति श्रीपरमरहस्यं सर्वमन्त्रार्थसारं भजते परमभक्त्या निष्ठलं निर्मलत्वमम् विलसित भुवि मध्ये पुत्रपौत्राभिवृद्धिं धनसकलसमृद्धिं भोगमोक्षफलप्रदम् ॐ भोगमोक्षफलप्रदम् ॐ नमः इति ॐ ह्रीं शिखाया मे हंस पातु शौ मे पातु ब्रह्मरन्ध्रके सर्वदा रौं च मां पातु वामदक्षे भागयोः ऐं ह्रीं श्रीं सर्वदा पातु षोडशी सुन्दरी परा ह्रीं ह्रीं क्लीं सर्वदा पातु ऐं सौं ॐ पातु मे सदा ह्रीं श्रीं ऐं पातु सर्वत्र क्रौं रं लं ह्रीं सदा मम क्लीं हं सकललेहली मे पातु सदा सौ क्लीं ममात्मा सौं ऐं ह्रीं क्लीं श्रिया पातु सबीजा षोडशाक्षरी अपादमस्तकं पातु महात्रिपुरसुन्दरी श्रीजयन्ती मस्तके मां पातु नित्यं विभूतये ह्रीं मङ्गला सदा नेत्रे पातु सर्वार्थसिद्धये क्लीं कालिका कर्णयुग्मं पातु सर्वशुभावः ऐं भारती घ्राणयुग्मं पातु सर्वजयाप्तये सौः करालीमुखं पातु सर्वलोकवशाप्तये ऐं शारदा सदा वाचं पातु साहित्यसिद्धये ॐ कपालिनी मे कर्णो पातु सद्गानसिद्धये ह्रीं दुर्गा सहिता पातु स्कन्धो देशौ सदा मम
श्रीं क्षमसहिता पातु हृदयं मम सर्वदा ककारसहिता धात्री पार्श्वयुग्मं सदावतु एकारसहिता स्वाहा पातु मे जठरं सदा इकारसहिता नाभिं स्वधा मां सर्वदावतु लकारसहिता ब्राह्मी पृष्ठदेशं सदावतु ह्रङ्कारस्सह माहेशी कटिं पातु सदा मम हकारसहिता गुह्यं कौमारी पातु सर्वदा सकारसहिता पातु वैष्णवी गुददेशकं हकारसहिता गुह्यं कौमारी पातु सर्वदा सकारसहिता पातु वैष्णवी गुददेशकं ककारयुक्तवाराही झयुग्मं तसदावतु हकारसहिता जानु युग्मं माहेन्द्रिमेवतु लकारयुक्ता चामुण्डा जङ्घायुग्मं सदावतु ह्रीङ्कारसहिता गुल्फं युग्मं लक्ष्मी सदावतु सकारयुक्ता मे पायात् युग्मे वा शिवदूतिका ककारसहिता प्राच्यां चण्डा रक्षतु सर्वदा लकारसहिताग्नेयां प्रचण्डा सर्वदावतु ह्रीङ्कारसहिता पातु दक्षिणे चण्डनायिका सौकारसहिता चण्ड वेगेनी निवृतेवतु ऐङ्कारसंयुता चण्ड प्रकाशा पातु पश्चिमे क्लिङ्कारसहिता पातु चण्डिका वायुगोचरे ह्रीङ्कारसहिता पातु चामुण्डा चोत्तरे मम श्रीङ्कारसहिता रौद्री पायाद्देशान्यके मम ऊर्ध्वं ब्रह्माणि मे रक्षेत् षोडशी सह सर्वदा अधस्ताद्वैष्णवी रक्षेत् पुनः षोडशी संयुता सर्वाङ्गं सर्वदा पातु संहिता भुवनेश्वरे जले दालानलेरण्ये मोहोत्पाते च सागरे दिवारात्रौ च मे रक्षेत् देवीं तारत्रयी मम इदं तु तुरिता संहितं षोडशाक्षरिकात्तमम् अवेद्यं कवचं वेद्यं मन्त्रबीजसमन्वितं योगिनी चक्रसहितं तव प्रीत्या प्रकाशितं धारयस्व मया दत्तं गोपिनीयं सुपुत्रगं न पुत्राय न शिष्याय बन्धुभ्यो च प्रकाशयेद इदं त्रिपुरसुन्दर्यात् स्तुतीयं कवचं शुभं गोपनीयं प्रयत्नेन मन्त्रवर्कक्रमोदितं प्रतारारभ्य सायन्तं कर्मवेदात्मौक्तिकं तत्फलं सववाप्नोति तुरीयकवचव्रतं दशदा मातृकान्यासं लघुषोडा ततः परं शक्तिन्यासं महाषोडां कृत्वा बाह्यान्तरं न्यसेत श्रीविद्यायां महान्यासं क्रमात् सावर्णतां व्रजेत पूजान्ते यत्फलं प्राप्त्यं तत्फलं कवचे व्रते संवत्सां दुग्धसंहिता साधकः कामधेनुवत त्रैलोक्यविजयादेयं कवचं परमाद्भुतं यथा चिन्तामणो पुत्र मनसा परिकल्पते तत्सर्वं लभते शीघ्रं मम वाक्यान्न संशयः सायुरारोग्य ऐश्वर्यं सदा सम्पत्प्रवर्धनं कवचस्य प्रभावेन त्रैलोक्यविजयी भवेत् अधिदीक्षात् नादेयं श्रद्धा विनिहतात्मने नाख्येयं यस्य कस्यापि कृतघ्नाय ततायिने शान्ताय गुरुभक्ताय देयं शुद्धाय साधने अज्ञातवा कवचं चेदं यो जपेत् परमदेवतां सिद्धिर्न जायते वत्स कल्पकोटिशतैरपि स एद च साक्षात् गुरु कवचं यस्तु पुस्तक त्रिरत्नं पठये नित्यं कवचं परममुत्तमं निशार्धे जपकाले वा शतप्रतं मन्त्रमन्त्रकः जगद्वन्द्यं भवेच्छिन्नं नात्र कार्या विचारणा सप्तकोटिमहामन्त्रा सवर्णा सुगणन्विताः सर्वे प्रसन्नतां यान्ति
सत्यं सत्यं न संशयः इति ते कथितं दिव्यं सगुणे भजनक्रमं निर्गुणं परमं वक्षे तुरीयं कवचं शृणु कवचस्य महात्मानं वर्णितं नैव शक्तये मूलादिब्रह्मरन्ध्रान्तं श्रीचक्रं समुदीरतेत देहमध्ये च सर्वस्वं श्रीचक्रं चिन्तयेत्सुता पञ्चाविंशत्पदं च अतुलं वितलं तथा सुतलं तातलातलं महातलं च पञ्चकं रसातलं षष्ठं वक्षे सप्तमं पातलोककं भूर्भुवस्वरमकेमेता मन्लोका जनस्तथा तपश्च सप्तलोकश्च भुवनानि चतुर्दश सर्वं श्रीभुवनं चैव निकारं विञ्चितयेत मानसे पूजयेध्यात्वा ज्योतिरूपं सुचिन्मम कवचं प्रदये वत्स राजराजेश्वरो भवेत् इति परमं रहस्यं सर्वमन्त्रार्थसारं भजते परमं भक्त्या निश्चरं निर्मलत्वमम् इति श्रीपरमरहस्यं सर्वमन्त्रार्थसारं भजते परमभक्त्या निश्चलं निर्मलत्वमम् विलसित भुवि मध्ये पुत्रपौत्राभिवृद्धिं धनसकलसमृद्धिं भोगमोक्षफलप्रदम् ॐ भोगमोक्षफलप्रदम् ॐ नम इति ॐ ह्रीं शिखाया मे हंस पातु शौमे पातु ब्रह्मरन्ध्रके सर्वदा रौं च मां पातु वामदक्षे भागयोः ऐं ह्रीं श्रीं सर्वदा पातु षोडशी सुन्दरी परा ह्रीं ह्रीं क्लीं सर्वदा पातु ऐं सौं ॐ पातु मे सदा ह्रीं श्रीं ऐं पातु सर्वत्र क्रौं रं लं ह्रीं सदा मम क्लीं हं सकललेहली मे पातु सदा सौ क्लीं ममात्मा सौं ऐं ह्रीं क्लीं श्रिया पातु सबीजा षोडशाक्षरी अपादमस्तकं पातु महात्रिपुरसुन्दरी श्रीजयन्ती मस्तके मां पातु नित्यं विभूतये ह्रीं मङ्गला सदा नेत्रे पातु सर्वार्थसिद्धये क्लीं कालिका कर्णयुग्मं पातु सर्वशुभावः ऐं भारती घ्राणयुग्मं पातु सर्वजयाप्तये सौः करालीमुखं पातु सर्वलोकवशाप्तये ऐं शारदा सदा वाचं पातु साहित्यसिद्धये ॐ कपालिनी मे कर्णो पातु सद्गानसिद्धये ह्रीं दुर्गा सहिता पातु स्कन्धो देशौ सदा मम श्रीं क्षमसहिता पातु हृदयं मम सर्वदा ककारसहिता धात्री पार्श्वयुग्मं सदावतु एकारसहिता स्वाहा पातु मे जठरं सदा इकारसहिता नाभिं स्वधा मां सर्वदावतु लकारसहिता ब्राह्मी पृष्ठदेशं सदावतु ह्रङ्कारस्सह माहेशी कटिं पातु सदा मम हकारसहिता गुह्यं कौमारी पातु सर्वदा सकारसहिता पातु वैष्णवी गुददेशकं हकारसहिता गुह्यं कौमारी पातु सर्वदा सकारसहिता पातु वैष्णवी गुददेशकं ककारयुक्तवाराही झयुग्मं तसदावतु हकारसहिता जानु युग्मं माहेन्द्रिमेवतु लकारयुक्ता चामुण्डा जङ्घायुग्मं सदावतु ह्रीङ्कारसहिता गुल्फं युग्मं लक्ष्मी सदावतु सकारयुक्ता मे पायात् युग्मे वा शिवदूतिका ककारसहिता प्राच्यां
चण्डा रक्षतु सर्वदा लकारसहिताग्नेयां प्रचण्डा सर्वदावतु ह्रीङ्कारसहिता पातु दक्षिणे चण्डनायिका सौकारसहिता चण्ड वेगेनी निवृतेवतु ऐङ्कारसंयुता चण्ड प्रकाशा पातु पश्चिमे क्लिङ्कारसहिता पातु चण्डिका वायुगोचरे ह्रीङ्कारसहिता पातु चामुण्डा चोत्तरे मम श्रीङ्कारसहिता रौद्री पायादेशान्यके मम ऊर्ध्वं ब्रह्माणि मे रक्षेत् षोडशी सह सर्वदा अधस्ताद्वैष्णवी रक्षेत् पुनः षोडशी संयुता सर्वाङ्गं सर्वदा पातु संहिता भुवनेश्वरे जले दालानलेरण्ये मोहोत्पाते च सागरे दिवारात्रौ च मे रक्षेत् देवीं तारत्रयी मम इदं तु तुरिता संहितं षोडशाक्षरिकात्तमम् अवेद्यं कवचं वेद्यं मन्त्रबीजसमन्वितं योगिनी चक्रसहितं तव प्रीत्या प्रकाशितं धारयस्व मया दत्तं गोपिनीयं सुपुत्रगं न पुत्राय न शिष्याय बन्धुभ्यो च प्रकाशयेत् इदं त्रिपुरसुन्दर्यात् स्तुतीयं कवचं शुभं गोपनीयं प्रयत्नेन मन्त्रवर्कक्रमोदितं प्रतारारभ्य सायन्तं कर्मवेदात्मोक्तिकं तत्फलं सववाप्नोति तुरीयकवचव्रतं दशदा मातृकान्यासं लघुषोडा ततः परं शक्तिन्यासं महाषोडां कृत्वा बाह्यान्तरं न्यसेत् श्रीविद्यायां महान्यासं क्रमात् सावर्णतां व्रजेत् पूजान्ते यत्फलं प्राप्त्यं तत्फलं कवचे व्रते संवत्सां दुग्धसंहिता साधकः कामधेनुवत त्रैलोक्यविजयादेयं कवचं परमाद्भुतं यथा चिन्तामणो पुत्र मनसा परिकल्पते तत्सर्वं लभते शीघ्रं मम वाक्यान्न संशयः सायुरारोग्य ऐश्वर्यं सदा सम्पत्प्रवर्धनं कवचस्य प्रभावेन त्रैलोक्यविजयी भवेत् अधिदीक्षात् नादेयं श्रद्धा विनिहतात्मने नाख्येयं यस्य कस्यापि कृतघ्नाय ततायिने शान्ताय गुरुभक्ताय देयं शुद्धाय साधने अज्ञातवा कवचं चेदं यो जपेत् परमदेवतां सिद्धिर्न जायते वत्स कल्पकोटिशतैरपि स एद च साक्षात् गुरु कवचं यस्तु पुस्तक त्रिरत्नं पठये नित्यं कवचं परममुत्तमं निशार्धे जपकाले वा शतप्रतं मन्त्रमन्त्रकः जगद्वन्द्यं भवेच्छिन्नं नात्र कार्या विचारणा सप्तकोटिमहामन्त्रा सवर्णा सुगणान्विताः सर्वे प्रसन्नतां यान्ति सत्यं सत्यं न संशयः इति ते कथितं दिव्यं सगुणे भजनक्रमं निर्गुणं परमं वक्षे तुरीयं कवचं शृणु कवचस्य महात्मानं वर्णितं नैव शक्तये मूलादिब्रह्मरन्ध्रान्तं श्रीचक्रं समुदीरतेत् देहमध्ये च सर्वस्वं श्रीचक्रं चिन्तयेत्सुता पञ्चाविंशत्पदं च अतुलं वितलं तथा सुतलं दातलातलं महातलं च पञ्चकं रसातलं षष्ठं वक्षे सप्तमं पातलोककं भूर्भुवस्वरमकेमेता मन्लोका जनस्तथा तपश्च सप्तलोकश्च भुवनानि चतुर्दश सर्वं श्रीभुवनं चैव निकारं विञ्चितयेत् मानसे पूजयेध्यात्वा ज्योतिरूपं शुचिन्मम कवचं प्रदये वत्स राजराजेश्वरो भवेत् इति परमं रहस्यं सर्वमन्त्रार्थसारं भजते परमं भक्त्या निष्ठरं निर्मलत्वमम् इति श्रीपरमरहस्यं सर्वमन्त्रार्थसारं
भजते परमभक्त्या निश्चलं निर्मलत्वमम् विलसित भुवि मध्ये पुत्रपौत्राभिवृद्धिं धनसकलसमृद्धिं भोगमोक्षफलप्रदम् ॐ भोगमोक्षफलप्रदम् ॐ नमः इति। ॐ ह्रीं शिखाया मे हंसः पातु शौ मे पातु ब्रह्मरन्ध्रके सर्वदा रौं च मां पातु वामदक्षे भागयोः ऐं ह्रीं श्रीं सर्वदा पातु षोडशी सुन्दरी परा श्रीं ह्रीं क्लीं सर्वदा पातु ऐं सौं ॐ पातु मे सदा ह्रीं श्रीं ऐं पातु सर्वत्र क्रौं रं लं ह्रीं सदा मम क्लीं हं सकललेहली मे पातु सदा सौ क्लीं ममात्मा सौं ऐं ह्रीं क्लीं श्रिया पातु सबीजा षोडशाक्षरी अपादमस्तकं पातु महात्रिपुरसुन्दरी श्रीजयन्ती मस्तके मां पातु नित्यं विभूतये ह्रीं मङ्गला सदा नेत्रे पातु सर्वार्थसिद्धये क्लीं कालिका कर्णयुग्मं पातु सर्वशुभावहा ऐं भारती घ्राणयुग्मं पातु सर्वजयाप्तये सौः करालीमुखं पातु सर्वलोकवशाप्तये ऐं शारदा सदा वाचं पातु साहित्यसिद्धये ॐ कपालिनी मे कर्णो पातु सद्गानसिद्धये ह्रीं दुर्गा सहिता पातु स्कन्धो दैशौ सदा मम श्रीं क्षमसहिता पातु हृदयं मम सर्वदा ककारसहिता धात्री पार्श्वयुग्मं सदावतु एकारसहिता स्वाहा पातु मे जठरं सदा इकारसहिता नाभिं स्वधा मां सर्वदावतु लकारसहिता ब्राह्मी पृष्ठदेशं सदावतु ह्रङ्कारस्सह माहेशी कटिं पातु सदा मम हकारसहिता गुह्यं कौमारी पातु सर्वदा सकारसहिता पातु वैष्णवी गुददेशकं हकारसहिता गुह्यं कौमारी पातु सर्वदा सकारसहिता पातु वैष्णवी गुददेशकं ककारयुक्तवाराही झयुग्मं तसदावतु हकारसहिता जानु युग्मं माहेन्द्रिमेवतु लकारयुक्ता चामुण्डा जङ्घायुग्मं सदावतु ह्रीङ्कारसहिता गुल्फं युग्मं लक्ष्मी सदावतु सकारयुक्ता मे पायात् युग्मे वा शिवदूतिका ककारसहिता प्राच्यां चण्डा रक्षतु सर्वदा लकारसहिताग्नेयां प्रचण्डा सर्वदावतु ह्रीङ्कारसहिता पातु दक्षिणे चण्डनायिका सौकारसहिता चण्ड वेगेनी निवृतेवतु ऐङ्कारसंयुता चण्ड प्रकाशा पातु पश्चिमे क्लीङ्कारसहिता पातु चण्डिका वायुगोचरे ह्रीङ्कारसहिता पातु चामुण्डा चोत्तरे मम श्रीङ्कारसहिता रौद्री पायादेशान्यके मम ऊर्ध्वं ब्रह्माणि मे रक्षेत् षोडशी सह सर्वदा अधस्ताद्वैष्णवी रक्षेत् पुनः षोडशी संयुता सर्वाङ्गं सर्वदा पातु संहिता भुवनेश्वरी जले दालानलेरण्ये मोहोत्पाते च सागरे दिवारात्रौ च मे रक्षेत् देवीं तारत्रयी मम इदं तु तुरिता संहितं षोडशाक्षरिकात्तमम् अवेद्यं कवचं वेद्यं मन्त्रबीजसमन्वितं योगिनी चक्रसहितं तव प्रीत्या प्रकाशितं धारयस्व मया दत्तं
गोपिनीयं सुपुत्रगं न पुत्राय न शिष्याय बन्धुभ्यो च प्रकाशयेद इदं त्रिपुरसुन्दर्यात् स्तुतीयं कवचं शुभं गोपिनीयं प्रयत्नेन मन्त्रवर्कक्रमोदितं प्रतारारभ्य सायन्तं कर्मवेदात्मोक्तिकं तत्फलं सववाप्नोति तुरीयकवचव्रतं दशदा मातृकान्यासं लघुषोडा ततः परं शक्तिन्यासं महाषोडां कृत्वा बाह्यान्तरं न्यसेत श्रीविद्यायां महान्यासं क्रमात् सावर्णतां व्रजेत पूजान्ते यत्फलं प्राप्त्यं तत्फलं कवचे व्रते संवत्सां दुग्धः संहिता साधकः कामधेनुवत त्रैलोक्यविजयादेयं कवचं परमाद्भुतं यथा चिन्तामनो पुत्र मनसा परिकल्पते तत्सर्वं लभते शीघ्रं मम वाक्यान्न संशयः सायुरारोग्य ऐश्वर्यं सदा सम्पत्प्रवर्धनं कवचस्य प्रभावेन त्रैलोक्यविजयी भवेत् अधिदीक्षात् नादेयं श्रद्धा विनिहतात्मने नाख्येयं यस्य कस्यापि कृतघ्नाया ततायिने शान्ताय गुरुभक्ताय देयं शुद्धाय साधने अज्ञातवा कवचं चेदं यो जपेत् परमदेवतां सिद्धिर्न जायते वत्स कल्पकोटिशतैरपि स एद च साक्षात् गुरु कवचं यस्तु पुस्तक त्रिरत्नं पठते नित्यं कवचं परममुत्तमं निशार्धे जपकाले वा शतप्रतं मन्त्रमन्त्रकः जगद्वन्द्यं भवेच्छिन्नं नात्र कार्या विचारणा सप्तकोटिमहामन्त्रा सवर्णा सुगणान्विताः सर्वे प्रसन्नतां यान्ति सत्यं सत्यं न संशयः इति ते कथितं दिव्यं सगुणे भजनक्रमं निर्गुणं परमं वक्षे तुरीयं कवचं शृणु कवचस्य महात्मानं वर्णितं नैव शक्तये मूलादिब्रह्मरन्ध्रान्तं श्रीचक्रं समुदीरतेत देहमध्ये च सर्वस्वं श्रीचक्रं चिन्तयेत् सुता पञ्चाविंशत्पदं च अतुलं वितलं तथा सुतलं दातलातलं महातलं च पञ्चकं रसातलं षष्ठं वक्षे सप्तमं पातलोककं भूर्भुवस्वरमकेमेता मन्लोका जनस्तथा तपश्च सप्तलोकश्च भुवनानि चतुर्दश सर्वं श्रीभुवनं चैव निकारं विञ्चितयेत मानसे पूजयेध्यात्वा ज्योतिरूपं शुचिन्मम कवचं प्रदये वत्स राजराजेश्वरो भवेत् इति परमं रहस्यं सर्वमन्त्रार्थसारं भजते परमं भक्त्या निष्ठरं निर्मलत्वमम् इति श्रीपरमरहस्यं सर्वमन्त्रार्थसारं भजते परमभक्त्या निष्ठलं निर्मलत्वमम् विलसित भुवि मध्ये पुत्रपौत्राभिवृद्धिं धनसकलसमृद्धिं भोगमोक्षफलप्रदम् ॐ भोगमोक्षफलप्रदम् ॐ नमः इति ॐ ह्रीं शिखाया मे हंस पातु शौ मे पातु ब्रह्मरन्ध्रके सर्वदा रौं च मां पातु वामदक्षे भागयोः ऐं ह्रीं श्रीं सर्वदा पातु षोडशी सुन्दरी परा ह्रीं ह्रीं क्लीं सर्वदा पातु ऐं सौं ॐ पातु मे सदा ह्रीं श्रीं ऐं पातु सर्वत्र क्रौं रं लं ह्रीं सदा मम क्लीं हं सकललेहली मे पातु सदा सौ क्लीं ममात्मा सौं ऐं ह्रीं क्लीं श्रिया पातु सबीजा षोडशाक्षरी
अपादमस्तकं पातु महात्रिपुरसुन्दरी श्रीजयन्ती मस्तके मां पातु नित्यं विभूतये ह्रीं मङ्गला सदा नेत्रे पातु सर्वार्थसिद्धये क्लीं कालिका कर्णयुग्मं पातु सर्वशुभावहा ऐं भारती घ्राणयुग्मं पातु सर्वजयाप्तये सौः करालीमुखं पातु सर्वलोकवशाप्तये ऐं शारदा सदा वाचं पातु साहित्यसिद्धये ॐ कपालिनेमे कर्णो पातु सद्गानसिद्धये ह्रीं दुर्गा सहिता पातु स्कन्धो दैशौ सदा मम श्रीं क्षमसहिता पातु हृदयं मम सर्वदा ककारसहिता धात्री पार्श्वयुग्मं सदावतु एकारसहिता स्वाहा पातु मे जठरं सदा इकारसहिता नाभिं स्वधा मां सर्वदावतु लकारसहिता ब्राह्मी पृष्ठदेशं सदावतु ह्रङ्कारस्सह माहेशी कटिं पातु सदा मम हकारसहिता गुह्यं कौमारी पातु सर्वदा सकारसहिता पातु वैष्णवी गुददेशकं हकारसहिता गुह्यं कौमारी पातु सर्वदा सकारसहिता पातु वैष्णवी गुददेशकं ककारयुक्तवाराही झयुग्मं तसदावतु हकारसहिता जानु युग्मं माहेन्द्रमेवतु लकारयुक्ता चामुण्डा जङ्घायुग्मं सदावतु ह्रीङ्कारसहिता गुल्फं युग्मं लक्ष्मी सदावतु सकारयुक्ता मे पायात् युग्मे वा शिवदूतिका ककारसहिता प्राच्यां चण्डा रक्षतु सर्वदा लकारसहिताग्नेयां प्रचण्डा सर्वदावतु ह्रीङ्कारसहिता पातु दक्षिणे चण्डनायिका सौकारसहिता चण्ड वेगेनी निवृतेवतु ऐङ्कारसंयुता चण्ड प्रकाशा पातु पश्चिमे क्लीङ्कारसहिता पातु चण्डिका वायुगोचरे ह्रीङ्कारसहिता पातु चामुण्डा चोत्तरे मम श्रीङ्कारसहिता रौद्री पायाद्देशान्यके मम ऊर्ध्वं ब्रह्माणि मे रक्षेत् षोडशी सह सर्वदा अधस्ताद्वैष्णवी रक्षेत् पुनः षोडशी संयुता सर्वाङ्गं सर्वदा पातु संहिता भुवनेश्वरी जले दालानलेरण्ये मोहोत्पाते च सागरे दिवारात्रौ च मे रक्षेत् देवीं तारत्रयी मम इदं तु तुरिता संहितं षोडशाक्षरिकात्तमम् अवेद्यं कवचं वेद्यं मन्त्रबीजसमन्वितं योगिनी चक्रसहितं तव प्रीत्या प्रकाशितं धारयस्व मया दत्तं गोपिनीयं सुपुत्रगं न पुत्राय न शिष्याय बन्धुभ्यो च प्रकाशयेद इदं त्रिपुरसुन्दर्यात् स्तुतीयं कवचं शुभं गोपनीयं प्रयत्नेन मन्त्रवर्कक्रमोदितं प्रतारारभ्य सायन्तं कर्मवेदात्मौक्तिकं तत्फलं सववाप्नोति तुरीयकवचव्रतं दशदा मातृकान्यासं लघुषोडा ततः परं शक्तिन्यासं महाषोडां कृत्वा बाह्यान्तरं न्यसेत श्रीविद्यायां महान्यासं क्रमात् सावर्णतां व्रजेत पूजान्ते यत्फलं प्राप्त्यं तत्फलं कवचे व्रते संवत्सां दुग्धसंहिता साधकः कामधेनुवत त्रैलोक्यविजयादेयं कवचं परमाद्भुतं यथा चिन्तामनो पुत्र मनसा परिकल्पते तत्सर्वं लभते शीघ्रं मम वाक्यान्न संशयः सायुरारोग्य ऐश्वर्यं सदा सम्पत्प्रवर्धनं कवचस्य प्रभावेन
त्रैलोक्यविजयी भवेत्। अधिदीक्षात् नादेयं श्रद्धा विनिहतात्मने नाख्येयं यस्य कस्यापि कृतघ्नाय ततायिने शान्ताय गुरुभक्ताय देयं शुद्धाय साधने अज्ञातवाक्कवचं चेदं यो जपेत् परमदेवतां सिद्धिर्न जायते वत्स कल्पकोटिशतैरपि स एतच्च साक्षात् गुरु कवचं यस्तु पुस्तक त्रिरत्नं पठये नित्यं कवचं परममुत्तमं निशार्धे जपकाले वा शतप्रतं मन्त्रमन्त्रकः जगद्वन्द्यं भवेच्छिन्नं नात्र कार्या विचारणा सप्तकोटिमहामन्त्रा सवर्णा सुगणान्विताः सर्वे प्रसन्नतां यान्ति सत्यं सत्यं न संशयः इति ते कथितं दिव्यं सगुणे भजनक्रमं निर्गुणं परमं वक्षे तुरीयं कवचं शृणु कवचस्य महात्मानं वर्णितं नैव शक्तये मूलादिब्रह्मरन्ध्रान्तं श्रीचक्रं समुदीरतेत् देहमध्ये च सर्वस्वं श्रीचक्रं चिन्तयेत्सुता पञ्चाविंशत्पदं च अतुलं वितलं तथा सुतलं तातलातलं महातलं च पञ्चकं रसातलं षष्ठं वक्षे सप्तमं पातलोककं भूर्भुवस्वरमकेमेता मन्लोका जनस्तथा तपश्च सप्तलोकश्च भुवनानि चतुर्दश सर्वं श्रीभुवनं चैव निकारं विञ्चितयेत् मानसे पूजयेध्यात्वा ज्योतिरूपं सुचिन्मम कवचं प्रदये वत्स राजराजेश्वरो भवेत् इति परमं रहस्यं सर्वमन्त्रार्थसारं भजते परमं भक्त्या निश्चरं निर्मलत्वमम् इति श्रीपरमरहस्यं सर्वमन्त्रार्थसारं भजते परमभक्त्या निश्चलं निर्मलत्वमम् विलसित भुवि मध्ये पुत्रपौत्राभिवृद्धिं धनसकलसमृद्धिं भोगमोक्षफलप्रदम् ॐ भोगमोक्षफलप्रदम् ॐ नमः इति।